अथ श्रीमद्भागवतम प्रथम स्कंदः अथ षोडश अध्यायः। सूत उवाच ततः परीक्षै द्विजवर्ष शिक्षया मही महाभागवतः शशासः यथा हि सुत्यामभिजात कोविदाः समाधिसन् विप्र महद्गुणस्तथा। स उत्तरस्य तनया मुपयेम इरावतिं जनमेजायादींश्चतुर्रस्तस्यामुत्पादयत् सुतान् आजहारस्वमेधांस्त्रीन् गङ्गायां भूरि दक्षिणान् सारद्वतं गुरुं कृत्वा देवा यत्राक्षिगोचरः निजग्राहौ जसावीरः कलिं दिग्विजये क्वचित् नृपलङ्गीधरं शूद्रं घ्नतं गोमिथुनं पदा। शौनक उवाच कस्य हेतुर्निजग्राह कलिं दिग्विजये नृपः नृदेव चिन्नधृक्शूद्रो कोश्यो गाम्य पदाहनत् तत्कथ्यतां महाभाग यदि कृष्णकथाश्रयम् अथ वास्य पदाम्भोज मकरन्दलिहां सतां किमनैरसदालापै रायुषो यत्सद्वयः क्षुद्रायुषां नृणामङ्ग मर्त्यानामृतमिच्छताम् इहोपहूत भगवान् मृत्युः सामित्रकर्मणि न कश्चिन्म्रियते तावद् यावदान्त इहान्तकः। एतदर्थं हि भगवान् आहुतं परमर्षिभिः अहो नृलोके पीयेते हरिलीलामृतं वचः। मन्दस्य मन्दप्रज्ञस्य वयो मन्दायुयश्च वै निद्रया ह्रियते नक्तं दिवा च व्यर्थकर्मभिः। सूत उवाच यदा परीक्षेत् कुरुजाङ्गले शृणोत् कलिं प्रविष्टं निजचक्रवर्तिते निशम्य वार्तामनति प्रियां ततः शरासनं संयुगसौण्डिराददे स्वलङ्कृतं श्यामतुरङ्गयोजितं रथं मृगेन्द्रध्वजमाश्रितः पुरात् वृतो रथास्वधिपपत्तियुक्तया स्वसेनया दिग्विजयाय निर्गतः। भद्रास्वं केतुमालं च भारतं चोत्तरान् कुरुन् किं पुरुषादीनि वर्षाणि विजित्य जगृहे वलिं तत्र तत्रोपशृण्वानः सपूर्वेषां महात्मनां प्रगीयमाणं च यशः कृष्णमाहात्म्यसूचकम् आत्मानं च पवित्रातमस्वध्यामोहस्त्रतेजसः स्नेहं च वृष्णिपार्थानां तेषां भक्तिं च केशवे तेभ्यः परमसन्तुष्टः प्रत्युज्जृम्भीतलोचनः महाधनानि वासांसि ददौ हारान् महामनः। सारथ्यपारसदसे वनसख्यदौत्य वीरासनानुगमनस्तवनप्रमाणां स्निग्धेषु पाण्डसुजगत प्रणतिं च विष्णोर्भक्तिं करोति निपतिश्चरणारविन्दे। तस्यैवं वर्तमानस्य पूर्वेषां वृत्तिमन्वहं नातिदूरे किलाश्चर्यं यदासीत् तन्निबोध मे धर्मः पदैकेन चरन् विच्छायमुपलभ्यगां पृच्छति स्म श्रुवदनां बीभत्सामीव मातरं। धर्म उवाच कच्चैद्भद्रेणामयमात्मनस्ते विच्छायासिस्नायते सन्मुखेन आलक्षये भवति मन्तराधिं दूरे बन्धुं शोचसि कञ्चनाम्ब पादैर्नूनं शोचसि मैकपाद मात्मानं वा विसलैर्भोक्ष्यमाणम् आहो सुरादिनहृतयज्ञभागान् प्रजा उत श्लीघवत्य वर्षति आरक्ष्यमाणः स्त्रिय उर्विबालान् शोचस्याथ पुरुषादैरिवार्तान् वाचां देवीं ब्रह्मकुले कुकर्म ब्रह्मण्यराजकुले कुलाज्ञरान् किं छत्रबन्धून् कलिनोपसृष्टान् राष्ट्राणि वातैरभरोपितानि इतस्ततो वासनपानवासः स्नानव्यायोन्मुखजीवलोकं यद्वाम्बते भूरि भरावतार कृतावतारस्य हरिर्धरित्री अन्तर्हितस्य स्मरति विसृष्टा कर्माणि निर्वाणविलम्बितानि।
इदं ममाक्षक्षुत बाधिमूलं वसुन्धरे येन विकर्षितासि कालेन वाते वलिनां वलियश्या सुरार्चितं किं ऋतमम्ब सौभगम्। धरण्युवाच भवान् हि वेद तत्सर्वं यन्मा धर्मानुपृच्छसि चतुर्भिर्वर्तसे येन पादैर्लोक सुखावहेः सत्यं शौचं दया शान्तिस् त्यागः संतोष आर्जवं शमो दमस्तपः साम्यं तितिक्षोपरतिं श्रुतं ज्ञानं विरक्तिरैश्वर्यं शौर्यं तेजोबलं स्मृतिः सात्रन्त्रं कौशलं कान्तिर्धैर्यं मार्दवमेव च प्रागलभ्यं प्रशयं शीलं सह ओजोबलं भगः गाम्भीर्यं स्थैर्यमास्तिक्यं कीर्तिर्मानोऽनहङ्कृतिः एते चान्ये च भगवन् नित्यः यत्र महागुणः पार्थ्या महत्तमिच्छर्भिर्न विस्मयन्ति स्म कर्हिचित् तेनाहं गुणपात्रेण श्रीनिवासेन साम्प्रतं शोचामि रहितं लोकं पाप्मना कलिनेच्छितं आत्मनं चानुशोचामि भवन्तं चामरोत्तमं देवान् पितृनिशिन् साधून् सर्वान् वर्णांस्तथाश्रमान् ब्रह्मादयो बहुतिथं यदपाङ्गमोक्ष कामास्तपः समचरन् भगवत्प्रपन्नः सा श्रीः स्वरसमरविन्दवनं विहाय यत्पादसौभगमलं भजते नुरक्ता तस्याहमब्जकुलिसाङ्कुशकेतुकेतिः श्रीमत्पदैर्भगवतः समलङ्कृताङ्गी त्रीनत्यरोच उपलभ्य ततोऽभिभूतिं लोकान् समां व्यस्थिजदुत्स्मयन्तीं तदन्ते यो वै ममातिभरमासुरवंसराज्ञा मक्षो हिणी सतमपा नुददात्मतन्त्रः तां दुस्तमो न पदमात्मनिपौरसेण सम्पादयन् यदुसुरम्यमभिभ्रदङ्गं कावे सहेतविरहं पुरुषोत्तमस्य प्रेमावलोकरुचिरस्मितवल्गुजल्पैः स्थैर्यं समानमहरन् मधुमानिनीनां रोमोत्सवो मम जदङ्घ्रे विटल्कितायः तयोरेवं कथयतो पृथिवीधर्मयोस्तदा परिच्छिन्नाम राजर्षिः प्राप्तः प्राचीं सरस्वतीम् इति श्रीमद्भागवते महापुराणे पारमहंसं संहितायां प्रथमस्कन्दे पृथिवीधर्मसंवादो नाम षोडशोऽध्यायः।